येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। ओं नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायप्रवर्तकेभ्यः नमो मुनिभ्यः नमो महद्भ्यः नमो गुरुभ्यः। To mute cannot take control. एवमस्ति अमृतवल्ली अमृतवल्ली पर्सन म्यूट करोमि। अस्तु अद्यतनकक्षां प्रारम्भं कुर्मः। अस्माभिः निर्जरशब्दस्य विषये ज्ञातम्। पूर्वस्यां कक्षायां निर्जरशब्दविषये ज्ञातम्। अस्यां कक्षायाम् आकारान्तः पुल्लिङ्गः विश्वपा शब्दः। इदानीं विश्वपा शब्दस्य रूपं एको अस्ति वा? नास्ति, सम्यक् एव अस्ति। सम्यक् अस्ति वा? विश्वपा शब्दस्य रूपम् एवम् अस्ति। विश्वपाः विश्वपौ विश्वपाः हे विश्वपाः हे विश्वपौ हे विश्वपाः विश्वपां विश्वपौ विश्वपः विश्वपा विश्वपाभ्यां विश्वपाभिः विश्वपे विश्वपाभ्यां विश्वपाभ्यः विश्वपः विश्वपाभ्यां विश्वपाभ्यः विश्वपः विश्वपोः विश्वपां विश्वपि विश्वपोः विश्वपासु। आकारान्तः पुल्लिङ्गः विश्वपा शब्दः अस्ति। अकारान्तः समाप्तः। अकारान्त सर्वनामशब्दाः समाप्ताः। निर्जर अकारान्त निर्जरशब्दः विशेषशब्दः समाप्तः। इदानीम् अजन्तपुल्लिङ्गप्रकरणे वयं स्मः। आकारान्तशब्दाः आरभ्यन्ते। आकारान्तपुल्लिङ्गः अस्ति वा इति प्रश्नः। अस्ति इति उत्तरं। तत्र विश्वपा इति शब्दः प्रसिद्धशब्दः अस्ति। तत्र ललितासहस्रनामे हाहाहुः मुखस्तुतायै नमः इति ललिता त्रिपुरसुन्दर्याः नाम अस्ति। हाहाहुः इति गन्धर्वौ तौ हाहा। तत्र हाहा इति आकारान्तशब्दः। आकारान्तः पुल्लिङ्गः हाहा शब्दः इति अस्ति। अग्रे हाहा शब्दस्य विषये अपि ज्ञानं प्राप्स्यामः। इदानीं विश्वपा शब्दस्य प्रक्रिया कथं भवति इति पश्यामः। विश्वपा शब्दस्य रूपाणि तु वयं दृष्टवन्तः। विश्वपा इत्यस्य अर्थः कः इत्युक्ते विश्वं पाति इति विश्वपा। पा रक्षणे इति धातुः अस्ति। अत्र पा पाने इति अपि अस्ति। पा पिबति तदपि अस्ति, परन्तु पा रक्षणे इति अस्ति। हरि ओम। Audio connection has been lost. Connection with GoToWebinar has been lost. इदानीं श्रूयते वा? आं जी। तत्र मध्ये मम इंटरनेट कनेक्शन अद्य भगवतः कृपया अद्य रात्रौ 8 वादने BSNL महोदयः आगतवान्। सः किञ्चित् रिपेर् कृत्वा गतवान्। अतः मध्ये क्लेशः स्यात्। यदि क्लेशः अस्ति चेत्
कृपया अस्माभिः विश्वपा शब्दस्य अर्थः कः इति पश्यामः। विश्वपा शब्दस्य पारक्षणे इति धातुः अस्ति, विश्वं पाति इति विश्वपा रक्षणार्थक पाधातुः अस्ति। पा पाने इति अस्ति, तस्य धातोः वयं तस्य स्वीकारं वयं न कुर्मः। एवं विश्वं पाति, तत्र विश्वं पाति इत्यत्र विश्व अम्पा विच् इति प्रत्ययः अस्ति। विच् इति प्रत्ययः अन्येभ्योऽपि दृश्यन्ते इति सूत्रेण विच् इति प्रत्ययः पादातोः विश्व इति उपपदे परे आगच्छति। तदा किं भवति? विश्वपा, तत् विश्व अम्पा इति भवति। वकारलोपः विच् वेरपृक्तस्य इत्यत्र विच् इत्यत्र वकारः अवतिष्ठते, तस्य वकारस्य लोपः भवति। अपृक्तः इत्युक्ते अपृक्त एकाल् प्रत्ययः। एवं विश्व अम्पा इति तिष्ठति। उपपदम् अतिङ् इति उपपदसमासः। उपपदसमासः यदा भवति विश्वपा इति भवति। सुपो धातु प्रातिपदिकयोः इति प्रत्ययलोपः, अम् इति प्रत्ययलोपः। यथा समासः भवति, इदानीं राजपुरुषः इत्यत्र राज्ञः पुरुषः भवति किल, तथा एव सीतायाः पतिः, सीतायाः इत्यत्र सीता नस् पति सु इति भवति। अत्र मध्ये सीताराममध्ये यः विभक्तिप्रत्ययः अस्ति सीता नस् इति, तस्य प्रत्ययस्य लोपः भवति। केन सूत्रेण इत्युक्ते सुपो धातु प्रातिपदिकयोः इति। समासः यदा विवक्ष्यते तदा किं भवति? सुपो धातु प्रातिपदिकयोः इत्यनेन विभक्तिलोपः भवति। तदनन्तरं समस्तपदं भवति। समस्तपदभवनानन्तरं पुनः विभक्तिप्रत्ययः भवति। एष एव समासप्रक्रिया। अत्रापि विश्वपा इत्यत्र विश्व अम्पा इति स्थिते सुपो धातु प्रातिपदिकयोः इति अम् इत्यस्य लोपः विश्वपा इति तिष्ठति। एवं विश्वपा इदानीं प्रातिपदिकं कृत् केन तस्य प्रातिपदिकसंज्ञा केन सूत्रेण इत्युक्ते कृत्तद्धितसमासाश्च इति। कथम् एतत् कृत्तद्धित तद्धितान्तं वा एतत् न तद्धितान्तं, समासः वा न समासः, समासः अपि अस्ति। विच् इति प्रत्ययः, तत्र विच् इति प्रत्ययः यः अस्ति तत् कृत् प्रत्ययः। अतः कृत्तद्धितसमासाश्च इति प्रातिपदिकसंज्ञा विश्वपा इत्यस्य विधीयते। एवं विश्वपा इत्यस्य प्रातिपदिकसंज्ञा अस्ति। इदानीं अग्रे किं भवति? अस्य विभक्तिप्रत्ययाः करणीयाः। एवं सुओजस् प्रथमाविभक्ति एकवचनविवक्षायां विश्वपासु इति भवति। तत्र केन सूत्रेण सौजसमोट् षष्ठाभ्यां बिस्ञेभ्यां व्यस्ञसिभ्यां व्यस्ञसोसां ञोस्सुप् इति सूत्रानुसारेण सुप्रत्ययः। तदनन्तरं सकारः इत्युक्ते उकारस्य इत्संज्ञा लोपः विश्वपारु इति भवति। विश्वपारु इति भवति। विश्वपाः खरवसानुर्विसर्जनीयः विश्वपाः। एवं विश्वपाः प्रथमाविभक्ति एकवचनरूपसिद्धिः एवं भवति। इदानीं प्रथमाविभक्ति द्विवचने विश्वपा औ इति स्थिते अस्माभिः प्रसिद्धसूत्रम् अस्माभिः किं पठितं? प्रथमयोः पूर्वसवर्णः इति पठितं। प्रथमयोः पूर्वसवर्णः इत्यस्य अर्थः कः? शारदा भगिनी, प्रथमा द्वितीयो। शारदा भगिनी, जी प्रथमयोः पूर्वसवर्णः इति सूत्रस्य अर्थः, सूत्रार्थः। पूर्वसवर्णः
प्रथमयोः इत्युक्ते प्रथमयोः प्रथमाद्वितीययोः अकः प्रथमाद्वितीययोः अचिपरे पूर्वसवर्णदीर्घः एकादेशः भवति स एव सूत्रार्थः अस्माभिः मध्ये मध्ये सूत्रार्थस्य स्मरणं कर्तव्यं नो चेत् सूत्रार्थः गच्छति केवलं सूत्रस्य स्मरणं भवति सूत्रार्थः सूत्रं किं कार्यं करोति सूत्रार्थः सूत्रे बहूनि पदानि भवन्ति अतः सर्वेषां पदानां सार्थक्यम् अस्माभिः अवश्यम् अवलोकनीयम् प्रथमयोः पूर्वसवर्णः इत्यस्य अर्थः अकः प्रथमाद्वितीययोः पूर्वसवर्णदीर्घः एकादेशः भवति अचिपरे इदानीं विश्वपा औ इति अस्ति अच् परकत्वम् अस्ति अकः पा इत्यत्र अकः अस्ति अकः इत्यत्र आकारः यद्यपि अस्ति सवर्णग्राहकः अस्ति प्रथमाद्वितीययोः तत्र प्रथमाद्विवचनम् अस्ति अतः प्रथमाविभक्तिः अस्ति एवं पूर्वसवर्णदीर्घः भवेत् इति प्रश्नः इदानीम् इति पूर्वसवर्णदीर्घसूत्रम् आगत्य अहं कार्यं करोमि अत्र इति पुनः मध्ये इंटरनेट कनेक्शन गतः पुनः आगतः कनेक्शन नेटवर्क एस्टाब्लिश्ड इति भवति यदा मध्ये गम्यते अहमेव स्थगयामि अनन्तरमेव प्रारम्भं करोमि इदानीं प्रथमयोः पूर्वसवर्णः इत्यस्य सूत्रार्थविवरणे वयं स्मः अकः प्रथमाद्वितीययोः अचिपरे पूर्वसवर्णदीर्घः एकादेशः स्यात् इति सूत्रार्थः इदानीम् अत्र विश्वपा औ इति स्थिते औ इत्यत्र अच् अस्ति विश्वपा इत्यत्र अक् अस्ति अतः अकः अचिपरे प्रथमाद्वितीययोः प्रथमाविभक्तिपरकत्वम् अस्ति प्रथमा औ इति प्रत्ययः प्रथमाविभक्तिप्रत्ययः अस्ति अतः इदानीं पूर्वसवर्णदीर्घः आगच्छति सूत्रम् आगत्य वदति अहमेव अद्य अत्र कार्यं करोमि इति वदति तदा उच्यते तदा दीर्घाझसि च इति सूत्रम् आगच्छति इदानीम् अहम् एकं प्रश्नं पृच्छामि अस्तु प्रथमयोः पूर्वसवर्णः इति अस्ति यदि अत्र पूर्वसवर्णदीर्घः प्राप्यते कः वर्णः प्राप्यते आकारः अस्ति औकारः अस्ति यदि अत्र पूर्वसवर्णदीर्घस्य प्राप्तिः अस्ति कः वर्णः प्राप्यते परव नास्ति महादेवन महोदय पूर्वसवर्ण
इदानीं प्रथमयोः पूर्वसवर्णः इति सूत्रं यदि आगच्छति चेत् विश्वपा औ इत्यत्र कः वर्णः आगच्छति? पूर्वसवर्णदीर्घः एकादेशः भवति इत्येव अर्थः किल? कः वर्णः आगच्छति? अस्तु महादेवन महोदय श्रूयते वा? महादेवन महोदय श्रूयते वा? आं जि श्रूयते। मध्ये पुनः कनेक्षन् गतः। अहम् इदानीं एतत् डाङ्गल् मध्ये कनेक्ट् कृतवान्। अस्तु पश्यामः। इदानीं प्रश्नः विश्वपा औ इति अस्ति। मम ओके, द्वितीयः प्रश्नः अस्ति, यदि पूर्वपरयोः इदानीम् इकारः अस्ति औकारः अस्ति तर्हि पूर्वसवर्णदीर्घः नाम कः वर्णः? आकारः अत्र तु आकारः औकारः अस्ति। आकारः औकारः अस्ति। आकारः अक्वर्णः, औकारः अच् वर्णः। अच् परे पूर्वसवर्णः एकादेशः स्यात्। पूर्वसवर्णः दीर्घः आकारः एव। अत्र तु सुलभतया वक्तुं शक्यते। अत्र सुलभतया वक्तुं शक्यते, परन्तु यदि इकारः अस्ति औकारः अस्ति तत्र ईकारः भवति। यदि उकारः अस्ति औकारः अस्ति चेत् ऊकारः भवति। ऋकारः औकारः अस्ति चेत् ऋकारः भवति। एवमेव अत्रापि पूर्वसवर्णदीर्घः नाम पूर्ववर्णस्य सवर्णः भवेत्, दीर्घः अपि भवेत्, एकादेशः भवेत् इति नियमः। एकादेशः नाम उभयोस्थाने आदेशः। अत्र आकार औकारयोः स्थाने यथा भवद्भिः उक्तम् आकारः एव आगच्छति। इदानीं तर्हि पूर्वसवर्णदीर्घः प्राप्ते अग्रिमसूत्रं दीर्घाज्जसि च दीर्घाज्जसि च इति सूत्रं कार्यं करोति। दीर्घाज्जसि च इति सूत्रं किं वदति? दीर्घात् जसि च पदत्रयं पूर्वसवर्णः इति अनुवृत्तिः। नादिचि इत्यतः न इचि इति अनुवर्तते। षष्ठाध्यायस्य प्रथमपादस्य सूत्रमेतत्। तर्हि दीर्घाज्जसि च इति सूत्रं
नादिचि इति सूत्रस्य अनन्तरं विद्यते। नादिचि इति सूत्रं किं करोति? यः कोऽपि वदति वा? नादिचि इचि परे हाँ पूर्वसवर्णदीर्घः न स्यात्। इचि परे पूर्वसवर्णदीर्घः न स्यात् इत्युक्ते निषेधसूत्रम् एतत्। निषेधसूत्रम् अत्रापि दीर्घाज्जसि च इत्यत्रापि नादिचि इति न आत् इचि इति तत्र पदच्छेदः। न इति अनुवृत्तिः अत्र अस्ति। न इचि पूर्वसवर्णः दीर्घात् जसि च एतानि पदानि सन्ति। इदानीम् एतानि पदानि उपयुज्य सूत्रार्थं कुर्मश्चेत् दीर्घात् जसि इचि च परे पूर्वसवर्णदीर्घः न भवति। तर्हि विश्वपा इत्यत्र दीर्घः अस्ति, आकारान्तः अस्ति, दीर्घः अस्ति। जसि इचि परे अत्र इच् परकत्वम् अस्ति, अतः पूर्वसवर्णदीर्घः न भवति। पूर्वसवर्णदीर्घः केन निर्दिष्टः? केन सूत्रेण? प्रथमयोः पूर्वसवर्णः इति सूत्रेण निर्दिष्टः। पूर्वं प्रथमयोः पूर्वसवर्णः आगत्य उक्तं सूत्रम् आगत्य अहमत्र पूर्वसवर्णदीर्घं करोमि इति तस्य मम कार्यमेतत् इति सूत्रेण उक्तं। तदा दीर्घाज्जसि च इति आगत्य वदति न भवतः अत्र कार्यं न भवति, यतोहि दीर्घवर्णः अस्ति। दीर्घाज्जसि च इति दीर्घ आकारान्तः दीर्घः अस्ति, अतः अत्र न भवति पूर्वसवर्णदीर्घः। तर्हि किम् अस्माभिः प्रक्रिया कृते किं कर्तव्यं? विश्वपा औ इति स्थितिः। किं कर्तव्यं? वृद्धिः। आ औ वृद्धिसन्धिः। वृद्धिरेचि इति वृद्धिः विश्वपौ इति भवतः। आ औ स्थाने औ भवति। एवं प्रथमाविभक्ति द्विवचनरूपम्। अवगतं वा सर्वैः? हाँ। अग्रिम बहुवचनरूपं विश्वपा जस् इति अस्ति। तत्रापि जस् इत्यत्र कस्य सूत्रस्य प्राप्तिः? प्रथमयोः पूर्वसवर्णः इत्यस्य प्राप्तिः अस्ति, परन्तु अकस्सवर्णे दीर्घः दीर्घात् जसि च इति उक्तम्, अतः अकस्सवर्णे दीर्घः इति अत्र आगत्य सवर्णदीर्घं करोति, विश्वपाः इति भवति। विश्वपास्, विश्वपार्, विश्वपाः इति प्रक्रिया। एवं अत्र विश्वपाः प्रथमाविभक्ति रूपाणि सिद्धानि। इदानीं प्रश्नः अस्ति, नादिचि इति सूत्रम् अस्ति किल? नादिचि इति सूत्रं किं करोति? नादिचि इति सूत्रमपि निषेधं करोति। कदा निषेधं करोति? आत् इचि परे निषेधः। अत्रापि स एव किल? किमर्थं पुनः दीर्घात् जसि च इति सूत्रम् इति प्रश्नः। तदा उच्यते नादिचि इति सूत्रं सर्वत्र कार्यं न करोति। यत् इदानीं गौरी शब्दस्य विषये, पपी शब्दस्य विषये तत्र आवश्यकं भवति दीर्घात् जसि च इति, तत्र तदर्थम् अत्र उक्तम्, अतः अत्रापि उपयोगं कुर्मः इति उत्तरम्। प्रश्नस्य अवगमनम् अभवत् वा? उत्तरमपि अवगतं वा? The question here is, why do we need Dirghat Jasicha when Nadichi is already there? Sadagopan Mahodayah किमपि वक्तुम् इच्छति? एकनिमिषम्।
I was wondering, Ah. no doubt there is hope for Dirgha Jasicha. But if we are going to, always Art is Dirgha. And Ichi is already there. If you are always going to use Dirgha Jasicha, where is the avakasa for Nadichi? Nadichi, the sutrasya avakasa eva nasti. नादिचि सूत्रस्य अवकाशः एव नास्ति. If you are going to use that now, then you never use the Nadichi. I'm sorry, I may be wrong. I was just wondering. When will we use Nadichi? See, in Ramau, Rama Shabda, there is a need for using Nadichi and Rama Shabda. आत् इत्युक्ते तत्र अकारस् आत् इचित आत् इस् पंचमी एकवचनम्. Okay. Oh, sorry. Okay. Thank you. In Nadichi, that is Panchami Ekasana. Nadichi. Not Dirgha. Okay. It is not Dirgha. Sorry. Thank you. किमर्थं So the question here is why kimartham. I have typed this as kimartham nadichi. Kimartham dirghajasicha iti sutram. Nadichi iti sutrena eva ishtasiddhi bhavati atrapi. Kimartham dirghajasicha iti pruthak sutram iti prashnaha. Tada uchyate atra tu phalam nasti. Parantu papi papyau papyaha इति शब्दे गौरी गौर्यौ गौर्यः इत्यत्र गौर्यौ इत्यत्र दीर्घाजसि च इति सूत्रस्य आवश्यकता अस्ति इति कारणतः पाणिनिना पृथक् सूत्रं कृतं तदत्र उपयुज्यते इत्येव अंशः. इदानीं विश्व प्रथमाविभक्ति बहुवचन रूपं सिद्धम्. अग्रिम रूपं हे विश्वपा हे विश्वपौ हे विश्वपः तत्तु ज्ञायते. विश्वपा अम् इति इदानीं तत्र संबोधन प्रथमाविभक्तौ हे राम इति भवति. हे राम इत्यत्र किं सूत्रं? हे राम अत्र किमर्थं हे विश्वपाः इति विसर्गः अस्ति. अत्र किमर्थं विसर्गः उच्यते? किमर्थं विसर्गस्य लोपः न भवति? तत्र किं सूत्रं प्रवर्तते? अत्र किं सूत्रं प्रवर्तते इति कोऽपि वक्तुम् अर्हति वा? हे राम इत्यत्र किं सूत्रं? येङ् ह्रस्वात् सम्बुद्धेः. येङ् ह्रस्वात् समुद्धेः. तर्हि कंडीशन किं? नियमः येङन्तः भवेत्, येङ् ह्रस्वः भवेत्. तदा सम्बुद्धेः. सम्बुद्धि इत्युक्ते एकवचनं सम्बुद्धिः. एकवचनं सम्बुद्धिः इत्युक्ते संबोधन प्रथमा विभक्ति एकवचन प्रत्ययस्य सम्बुद्धिसंज्ञः अस्ति. अतः तस्य लोपः येङ् ह्रस्वात् सम्बुद्धेः इति सूत्रेण. सूत्रार्थः कः? पुनः स्मरामः. येङन्तात् ह्रस्वान्तात् च अङ्गात् हल्लुप्यते वा? हल्लुप्यते सम्बुद्धेश्चेत्. हल्लुप्यते सम्बुद्धेश्चेत् इति सूत्रार्थः. हल्लुप्यते एवं स इति अस्ति किल, स इति लुप्यते, हल्लुप्यते. सम्बुद्धिसंज्ञः
यदि सम्बुद्धिसंज्ञाः अस्ति चेत् हल् लुप्यते। अत्र तु परन्तु येङन्तः भवेत् ह्रस्वान्तः भवेत्। अत्र ह्रस्वमपि नास्ति येङन्तमपि नास्ति, आकारान्त दीर्घः अस्ति, अतः हल् न लुप्यते। अतः हे विश्वपाः इति आगच्छति। हे विश्वपा, हे विश्वपास्, हे विश्वपार्, हे विश्वपाः इति रूपसिद्धि। अवगतं वा? आम्। हा, अस्तु। हे विश्वपौ हे विश्वपाः समानम्। इदानीं द्वितीयाविभक्ति एकवचनरूपं विश्वपा अम् इति भवति। अमि पूर्वः इति पूर्वरूपम्। अनन्तरं विश्वपां विश्वपौ तदपि औट् इत्यत्र किमपि कोऽपि विशेषः नास्ति। इदानीं विश्वपाशस् इति करणीयम् अस्ति। द्वितीया विभक्ति बहुवचनरूपं विश्वपाशस् इति करणीयम् अस्ति। इदानीं ततः पूर्वं सूत्रद्वयं संज्ञाद्वयम् उच्यते। एतदेव बहु प्रधानः अंशः। अग्रिमसूत्रत्रयं next three sutras are the most important sutras of Ajanta Pullinga Prakaranam. Sud anapumsakasya sut anapumsakasya iti sutra padachchedaha. Anapumsakasya ityukte na napumsakasya nai samasaha. Atra sut ityukte किम इत्युक्ते सु औजस् अम् औट् शस्। सु औजस् अम् औट् इत्यत्र सुट् इति प्रत्याहारः। सुट् इति प्रत्याहारः स्क्रीन् मध्ये दृश्यते वा? सुट् इति प्रत्याहारः। एतानि सु आदीनि स्वादि, सु आदि स्वादि, स्वादि पंचवचनानि। पंचवचनानि नाम प्रथमाविभक्ति एकवचनं, द्विवचनं, बहुवचनं, द्वितीयाविभक्ति एकवचनं, द्वितीयाविभक्ति द्विवचनं। स्वादि पंचवचनानि एतस्य सर्वनामस्थानसंज्ञानि स्युः। कदा? अक्लीबस्य नपुंसकलिङ्गं विहाय, नपुंसकलिङ्गं विहाय पुल्लिङ्गे स्त्रीलिङ्गे सु औजस् अम् औट् इत्यस्य सर्वनामस्थानम् इति संज्ञा। सर्वनामस्थानम् इति संज्ञा। इट इज कॉल्ड सर्वनामस्थानम्, नॉट सर्वनाम। सर्वनामस्थानम् सम्यक् अवगन्तव्यम्। सुट् अनपुंसकस्य सुलभमस्ति, संज्ञासूत्रमस्ति, केवलम् इट इज डिफैनिंग समथिंग। संज्ञासूत्रमस्ति, सर्वनामस्थानम् इति संज्ञा विधीयते। कस्य विधीयते? सु औजस् अम् औट् पंचप्रत्ययानां संज्ञा विधीयते। का संज्ञा विधीयते? सर्वनामस्थानम् इति संज्ञा विधीयते। सुडनपुंसकस्य इति सूत्रार्थः कः? स्वादि पंचवचनानि सर्वनामस्थान संज्ञकानि स्युः। अनपुंसकस्य इति उक्तत्वात् केवलं पुल्लिङ्गे स्त्रीलिङ्गे एषा संज्ञा भवति इति ज्ञातव्यम्। एतत् प्रथमः अंशः। इदानीम् अस्य सूत्रस्य प्रवृत्तिः अत्र कुतः इत्युक्ते अग्रिमसूत्रे अस्य प्रयोगः अस्ति। अग्रिमसूत्रे स्वादिषु असर्वनामस्थाने। इदानीम् अस्माभिः अष्टाध्यायीम् एकवारं द्रष्टव्यं भवति। प्रथमाध्यायस्य चतुर्थपादस्य 17तमं सूत्रं स्वादिष्वसर्वनामस्थाने इति। ततः पूर्वं सुप्तिङन्तं पदम् इति सूत्रं विद्यते। ततः पूर्वं नाम 14तमं सूत्रं सुप्तिङन्तं पदम् इति अस्ति। तत्र पदम् इति हाइलाइटेड वर्ड अस्ति। इत्युक्ते पदम् इति अनुवृत्तिः अस्ति। अत्रापि स्वादिषु असर्वनामस्थाने
पदम् इति अनुवृत्तिः अस्ति। इदानीम् अस्य सूत्रस्य अर्थः स्वादिषु। स्वादिषु नाम इदानीम् अत्र स्वादिषु नाम कः इत्युक्ते न तु सु औजस् इति 21 प्रत्ययाः इति न स्वीकर्तव्यम्। तर्हि किं स्वीकर्तव्यम् इति प्रश्नः। इदानीं सर्वे किञ्चित् अष्टाध्यायीं स्वीकुर्वन्तु। अष्टाध्यायी मध्ये सुडनपुंसक एकनिमिषम् सुप्तिगन्तं पदम् इदानीं सुप्तिगन्तं पदं लब्धं वा सर? हाँ, सुप्तिगन्तं पदं स्वादिषु असर्वनामस्थाने लब्धं वा? लब्धं। पदम् इति पदस्य अनुवृत्तिः भवति। स्वादिषु असर्वनामस्थाने इत्यत्र अनुवृत्तिः अस्ति। एतत् दृष्ट्वा इदानीं चतुर्थाध्यायं प्रति आगच्छतु कृपया। चतुर्थाध्यायः सु औजस् इति अस्ति। चतुर्थाध्यायं प्रति एकनिमिषम् आगच्छतु। चतुर्थाध्यायस्य प्रथमसूत्रं किम्? ज्ञाप्रातिपदिकात्। समीचीनं। ज्ञाप्रातिपदिकात् इति प्रथमसूत्रं। तदनन्तरं स्वौजसमौट् इति तत् सूत्रम् अस्ति। स्वौजसमौट् षष्ठाभ्यां प्रत्ययानां सूत्रमस्ति। इदानीं स्वादिषु इत्युक्ते कप् प्रत्ययावधिषु स्वादिषु इति स्वीक्रियते। कप् इति कुत्र अस्ति इति पश्यामः। एकनिमिषं वदामि अहम्। उरः प्रभृतिभ्यः कप् इति अस्ति प्रायः। तत् पञ्चमाध्यायस्य उरः प्रभृतिभ्यः कप् इति लब्धं वा कुत्रापि? 5 पञ्चमाध्यायस्य चतुर्थपादे 5 4 51 वा 151 5 4 151 तदस्ति। 5 4 151 कृपया पश्यतु तत्र लभ्यते वा इति। पञ्चमाध्यायः। पञ्चमाध्यायः। इदानीम् एवमस्ति। इदानीं ज्ञातम्। अस्य सूत्रस्य अर्थः इदानीं स्वादिप्रत्ययाः नाम के इति प्रश्नः। स्वादिप्रत्ययाः नाम चतुर्थाध्यायस्य द्वितीयसूत्रस्य सु औजस् इति आरभ्यते किल। ततः प्रभृति उरः प्रभृतिभ्यः कप्
इति सूत्रपर्यन्तं ये ये प्रत्ययाः मध्ये सन्ति ते सर्वे प्रत्ययाः स्वादिप्रत्ययाः इति उच्यन्ते। अस्माकं नामपदस्य विषये 21 सुऔजस् इति सुप्रत्ययाः 21 सन्ति, परन्तु स्वादिप्रत्ययाः नाम सुऔजस् अम् औषस् ततः प्रभृति उरः प्रभृतिभ्यः कप् इति पर्यन्तं सर्वे प्रत्ययाः स्वादिप्रत्ययाः इति उच्यन्ते। एतत् सम्यक् अवगन्तव्यम्। ततः आरभ्य इतः पर्यन्तम्। इदानीम् अनेन सूत्रेण किं विधीयते? संज्ञा विधीयते। का सा संज्ञा? पद इति संज्ञा। अस्माकं समीपे सुप्तिगन्तं पदम् इति अस्ति किल? अस्तु, तदपि भवतु। अन्यत्रापि इदानीं लोके अपि महादेवन् इति एकः एव महादेवन् नास्ति, अन्यः अपि महादेवन् अस्ति। ततः पदम् इति अन्या संज्ञा अस्ति। अत्रापि पदसंज्ञा विधीयते। पदसंज्ञा विधीयते अनेन सूत्रेण। तर्हि पदसंज्ञा केषां पदसंज्ञा भवति इति प्रश्नः। तदा उच्यते कप् प्रत्ययावधिषु स्वादिषु, स्वादिषु आरभ्य कप् प्रत्ययपर्यन्तम् असर्वनामस्थानेषु परतः। असर्वनामस्थानं नाम सर्वनामस्थानं नाम किम्? सर्वनामस्थानं नाम सुऔजस् अम् औट् पञ्चप्रत्ययाः। सर्वनामस्थानं विहाय असर्वनामस्थानेषु परतः पूर्वं पदसंज्ञं स्यात्। पूर्वं नाम ततः पूर्वं यः शब्दः भवति, राम इति शब्दः भवति, कोऽपि इदानीं विश्वपा शब्दः अस्ति। विश्वपा शब्दः असर्वनामस्थानपरः शस् इति प्रत्ययः तर्हि विश्वपा इत्यस्य पदसंज्ञं भवति इति अस्य सूत्रस्य अर्थः। अवगतं वा? See, the sannyas are different. Sannyas are being given to different parts. पूर्वं तु प्रत्ययस्य संज्ञा, सुडनपुंसकस्य सर्वनामस्थानम् इति प्रत्ययस्य संज्ञा तत्, न तु प्रकृतेः। अत्र तु प्रकृतेः संज्ञा। प्रकृतेः का संज्ञा? पदसंज्ञा। पदसंज्ञा विधीयते। केषां पदसंज्ञा? अस्माभिः द्रष्टव्यं। स्वादिषु यदि स्वादिप्रत्ययाः सन्ति वा परे, स्वादिप्रत्ययाः यदि सन्ति, सर्वनामस्थानप्रत्ययाः वा ते, यदि सर्वनामस्थान संज्ञा तेषाम् अस्ति चेत् तर्हि पदसंज्ञा न भवति। अस्तु, सर्वनामस्थानं नास्ति। कस्य? शस् इति प्रत्ययस्य विश्वपा शब्दस्य विश्वपा शस् इति स्थिते शस् इति स्थिते विश्वपा इत्यस्य शस् इत्यस्य सर्वनामस्थानसंज्ञा नास्ति। अतः शस् पूर्वं यदस्ति विश्वपा, तस्य पदसंज्ञा अस्ति। विश्वपा शस् इत्यत्र विश्वपा इत्यस्य पदसंज्ञा। सुऔजस् अम् औट् शस् इत्यत्र सुऔजस् अम् औट् इत्यस्य सर्वनामस्थानसंज्ञा। तत्र प्रत्ययानां संज्ञा, अत्र प्रकृतेः संज्ञा। एतदेव भेदः, एषः एव भेदः। इदानीं पुनः सूत्रार्थम् एकवारं स्मरतु। कप्रत्ययावधिषु स्वादिषु असर्वनामस्थानेषु परतः पूर्वं पदसंज्ञं स्यात्। इदानीम् अस्माभिः पदसंज्ञा विहिता। कस्य? विश्वपा इति शब्दस्य शस् प्रत्यये परे। इदानीम् अग्रिमसूत्रं यचि भम् इति अस्ति। अत्रापि संज्ञासूत्रमेव।
अत्रापि संज्ञासूत्रमेव एतदपि यचि भम् इत्यत्र यचि इत्यत्र यु च अच् च इति अस्ति यु च अच् च यचि तर्हि किं भवति यु च अच् च यच् भवति तस्मिन् यचि भवति समासः एवं यु च अच् च तस्मिन् यचि यचि भम् भम् इति संज्ञा नेम संज्ञा कस्य भसंज्ञा विहितः इत्युक्ते यकारादिषु अजादिषु कप्रत्ययावदिषु स्वादिषु असर्वनामस्थानेषु परतः पूर्वं भसंज्ञं स्यात्। इदानीं स्वादिषु असर्वनामस्थानेषु कप्रत्ययावदिषु एतेषु पदत्रयेषु किमपि सन्देहः अस्ति वा? कस्यापि सन्देहः अस्ति वा? न। हाँ, कप्रत्ययावदिषु स्वादिषु नाम सु आरभ्य सुओजस् इत्यतः सु इत्यते आरभ्य कप् उरप्रभृतिभ्यः कप् पर्यन्तं ये प्रत्ययाः भवन्ति तेषां सर्वेषां कप्रत्ययावदिषु इति उच्यते। स्वादिषु कप्रत्ययावदिषु। हाँ, असर्वनामस्थानेषु सर्वनामस्थान भिन्नाः इत्युक्ते पञ्चप्रत्ययाः अस्माभिः त्यक्तव्याः। हाँ, इदानीं पुनः एकम् एक्स्ट्रा कंडीशन अत्र ऐड क्रियते युज्यते अजादिषु अजादिः यदि अस्ति यकारादिः यदि अस्ति तर्हि भसंज्ञः भवति भ इति संज्ञा भवति। इदानीं प्रश्नः झटिति आगच्छति कस्यचित् some pratyas have got two names. First five to is very clear. पुल्लिंग स्त्रीलिंगे पंच प्रत्ययानां बसंज्ञापि नास्ति पदसंज्ञापि नास्ति तत्तु सर्वनामस्थानम्। तत्तु सर्वनामस्थानम् इति प्रत्ययानां संज्ञा तत्तु वेरी क्लियर अस्ति। इदानीं शस् आरभ्य उरः प्रभृतिभ्यः कप् पर्यन्तं किम् अस्ति? संज्ञाद्वयं भवितुमर्हति, पदसंज्ञा भसंज्ञा। पदसंज्ञा कदा? पदसंज्ञा कप्रत्यावदिषु स्वादिषु असर्वनामस्थानेषु परतः सर्वेषां पदसंज्ञा आगता। इदानीं पुनः एकं सूत्रम् आगत्य वदति यचि भम् इति। एक बाम्ब स्थापयति, टैम् बाम्ब। भवता पदसंज्ञा विहिता, इदानीं भम् अहं भसंज्ञा भ इति नाम ददामि। कुत्र ददाति भवान्? अहं सर्वत्र न गच्छामि, अहं तु अजादि प्रत्ययः यत्र अस्ति तत्रैव गच्छामि, यकारादि प्रत्ययः यत्र अस्ति तत्रैव अहं गच्छामि। अस्तु, किं कार्यं करोति भवान्? भ इति नाम ददामि, तर्हि ममापि पद इति मयापि पद इति नाम दातव्यं। किं कुर्मः इति प्रश्नः। एतावत् पर्यन्तम् अवगतं वा? आम्। तदा उच्यते आकडारादेका संज्ञा। आकडारादेका संज्ञा, आकडारादेका संज्ञा। पुनः अष्टाध्यायीं स्वीकुर्वन्तु। अत्र अष्टाध्यायीं विना कार्यं न शक्यते। अस्माभिः प्रतिसूत्रम् एवमेव कर्तव्यम्। अष्टाध्यायीं स्वीकृत्य द्रष्टव्यं सूत्रं कुत्र अस्ति इत्यादि। समयस्य अभावात् अहं तु अग्रे गच्छामि सूत्रसङ्ख्याम् उक्त्वा, परन्तु भवन्तः पठनसमये कृपया अष्टाध्यायीं स्वीकृत्य संख्या समीचीनमस्ति वा स्लैड् मध्ये इति द्रष्टुं, मया सम्यक् लिखितं वा स्लैड् मध्ये इति द्रष्टुम् अवश्यं पश्यतु। आकडारादेका संज्ञा कुत्र अस्ति सूत्रम्? प्रथमाध्याये चतुर्थपादे चतुर्थपादस्य प्रथमं सूत्रं।
आकडारादेका संज्ञा विप्रतिषेधे परं कार्यं यूस्त्राख्यो नदी लब्धम् एकनिमिषम् अहमपि स्वीकरोमि कदाचित् ममापि भ्रमः भवति आकडारादेका संज्ञा इदानीं द्वितीयाध्याये आकडारादेका संज्ञा इति सूत्रं लब्धं तत्र पार्श्वे संख्या लिखिता वा 2 to 38 2 to 38 कुत्र अस्ति इति पश्यन्तु 2 to 38 कडारा कर्मधारये इति सूत्रं विद्यते इदानीं पाणिनिः किं वदति अत्र पश्यन्तु भो आकडारादेका संज्ञा इति अधिकारसूत्रम् एतद् अधिकारसूत्रं किं वदति एवं वदति भो कडारा कर्मधारये इति सूत्रपर्यन्तं सर्वत्र एका एव संज्ञा नाम इदानीं नदी अग्रिमसूत्रम् आकडारादेका संज्ञा विप्रतिषेधे परं कार्यं यूस्त्राख्यो नदी इति अस्ति तृतीयसूत्रे नदी संज्ञा विहिता इदानीम् अस्माकं प्रश्नः भवितुमर्हति नदी इति एका एव संज्ञा सर्वत्र प्रचलति वा एका एव संज्ञा सर्वत्र वा इति पाणिनेः अभिप्रायः तादृशः न सः वदति अत्र यदि कान्फ्लिक्ट् आफ् इण्ट्रेस्ट् अस्ति कान्फ्लिक्ट् आफ् इण्ट्रेस्ट् इति कार्पोरेट् मध्ये वदामः कान्फ्लिक्ट् आफ् इण्ट्रेस्ट् अत्र कान्फ्लिक्ट् किम् अस्ति बसंज्ञापि अस्ति पदसंज्ञापि अस्ति एकस्य मनुष्यस्य नामद्वयम् एकस्य पदस्य संज्ञाद्वयं तदा उच्यते पाणिनिः संज्ञाद्वयं सर्वत्र भवितुमर्हति परन्तु आकडारादेका संज्ञा इति अधिकारसूत्रस्य व्यापकत्वं यावत्पर्यन्तम् अस्ति तावत्पर्यन्तम् एकस्य एका एव संज्ञा इति नियमः अधिकारसूत्रनियमः अतः इदानीं बसंज्ञा वा पदसंज्ञा वा एक एव अस्माभिः चेतव्यः कदाचित् द्वयम् आगच्छति चेत् इदानीं विश्वपा शस् इत्यत्र विश्वपा इत्यस्य पदसंज्ञापि आगता बसंज्ञापि आगता इदानीं शस् इत्यत्र अजादिः अस्ति अनुबन्धं विहाय अस्माभिः स्वीकर्तव्यः अनुबन्धं नाम इत्संज्ञां निष्कास्य शस् इत्यत्र अस् इति एव भवति विश्वपा अस् इति भवति अजादिप्रत्ययः अस्ति इदानीं बसंज्ञा पदसंज्ञयोः झगड़ा इत्युक्ते कलहः पाणिनिना किम् उक्तम् आकडारादेका संज्ञा इति उक्तम् आकडारादेका संज्ञा इत्युक्ते एका एव संज्ञा भवितुमर्हति पूर्वस्य पदसंज्ञा वा बसंज्ञा वा इदानीं यदि बसंज्ञा भवति तर्हि बसंज्ञानिमित्तकार्याणि भवन्ति यदि पदसंज्ञा भवति पदसंज्ञानिमित्तकार्याणि भवन्ति एषः एव नियमः किमर्थं पदसंज्ञा बसंज्ञा विधीयते तन्निमित्तकार्याणि अग्रे भवन्ति इति कारणतः विधीयते अतः इदानीं तदा उच्यते या परा अनवकाशा तस्यैव संज्ञा भवेत् इदानीं यथा सदगोपन् महोदयः उक्तवान् अवकाशः इति कश्चन शब्दं प्रयुक्तवान् सः अवकाशः नाम सावकाशः निरवकाशः वा अनवकाशः अत्र अनवकाशः इति मूले अस्ति अनवकाशः इदानीं सावकाशः इत्युक्ते आपर्च्युनिटी तत्र मैनेजमेंट मध्ये अपि वयं वदामः opportunity we should not lose our opportunity strength weaknesses opportunity threats SWOT analysis इति कुर्मः तथैव opportunity सावकाशत्वं द्वयोः संज्ञयोः अस्ति यदि द्वयोः संज्ञयोः प्राप्तिः अस्ति
या संज्ञा अनवकाशा अस्ति परा च अस्ति तस्यैव प्रवृत्तिः इति नियमः। इदानीं अत्र परा इति कदा उच्यते? विप्रतिषेधे परं कार्यम् इति तदर्थम् उच्यते। विप्रतिषेधे परं कार्यं कदा भवति? यदा सूत्रद्वयस्य प्रवृत्तिः भवति वा इति आशङ्कायां विप्रतिषेधे परं कार्यम् इति तुल्यबलविरोधे सति एव विप्रतिषेधे परं कार्यम्। अत्र तुल्यबलविरोधः अस्ति वा इति द्रष्टव्यम्। इदानीं भसंज्ञा कुत्र गच्छति? केवलम् अजादिस्थाने गच्छति। अजादिप्रत्ययानां स्थाने भसंज्ञा गच्छति। परन्तु पदसंज्ञायाः बहूनि स्थानानि सन्ति। न केवलम् अजादिः, हलादिः, सर्वत्र हलादि, तत्र तस्य अवकाशः तु हलादि मध्ये अस्ति। अतः यदि अत्र भसंज्ञां निवार्य पदसंज्ञा क्रियते तर्हि भसंज्ञायाः स्थानं कुत्र इति पश्यामः। यदि अस्माभिः अवगतं वा? इफ सपोज वी अलो पदसंज्ञा टू टेक ओवर in Vishwapa plus Shas. In Vishwapa Shas, there are two sanyas possible, Padasanya and Basanya. Panini has said Akadara Deka Sanya. If this is in this Adhikara, whatever sutra comes, you can have only one Sanya. So you decide which Sanya. Then which Sanya to use? Ya Para Anavakashacha. If there is Vipratishede, if there is Tulya Bala Viroda, we can use Vipratishede Parankaryam and say Parasanya Vidhiyate. We can use that. If Tulya Bala Virodha is not there, that means one is Avakasha, one is Anavakasha. How do you know which is Avakasha and which is Anavakasha? Atra Padasanya Sarvatra Gantum Arhati. Ataha Tasya Sthanam opportunity Bahu Asti. Basanya Krite Ajadi Pratyaha Eva Sthanam. Ajadihi Yakaradihi. Yakaradihi Ajadihi. Tarhi Basanya Yadi Atra Padasanya Kriyate Vishwapashas Ityatra Padasanya Kriyate Tarhi Basanya Krite Sthanameva na labhyate. Ataha Anavakasha Ataha Atra Anavakashatvat Atra Mulakaraha Kim Atra Mulakaraha Uktavan va Nava iti aham na janami. Parantu aham tu vadan gachan asmi. Yapa Uktavan. इत्यतः प्राक् एकस्य एका एव संज्ञा ज्ञेया या परा अनवकाशा च इति उक्तवान्. या परा अनवकाशा च. या परा अस्ति नो चेत् अनवकाशा भवेत् तस्यैव संज्ञा भवेत्. अतः शशादौ बसंज्ञा एव न तु पदसंज्ञा इति स्थितिः. इदानीम् एकं कार्यं कुर्मः. बहु वेरी इम्पार्टेंट कार्यम् एतत्. कृपया सर्वे भवतः नोटबुक मध्ये वा पेज मध्ये सु औजस् 21 प्रत्ययान् लिखन्तु. कृपया इदानीं निमेषद्वयं ददामि. सु औजस् अम् औट्शस् ताभ्यां बिस् ङेभ्यां ब्यस् ङसिभ्यां ब्यस् ङस् ओस् आम् ङियोस् सुप्. इदानीम् अस्माकं सर्वैः लिखितं वा? एकनिमिषम्.
इदानीं स्क्रीन् मध्ये दृश्यते वा सुओजस्? आम्। हा, इदानीं भवन्तः एकं पेन्सिल् स्वीकृत्य पञ्चप्रत्ययानां कलर् वा किमपि कृत्वा सर्कल् कृत्वा सर्वनामस्थानम् इति संज्ञा इति स्थापयन्तु। पञ्चप्रत्ययानां सर्वनामस्थानम् इति स्थापयन्तु। सर्वनामस्थानसंज्ञा तत्रापि नोट् भवेत् पुल्लिङ्गे स्त्रीलिङ्गे एव। एतत्तु पुल्लिङ्गे स्त्रीलिङ्गे एव। हेडिङ्ग् उपरि एकनिमिषम्, उपरि हेडिङ्ग् मध्ये पुल्लिङ्गे स्त्रीलिङ्गे एव किम् अस्ति? सर्वनामसंज्ञा अस्ति। इदानीं शस् इत्यत्र वयम् एकं परिवर्तनं कुर्मः। अस् इति भवति किल, अतः अस् इति प्रत्ययः अस्ति। टा इत्यस्य आ इति टाङसिङसामिनात् स्याः। ङे इत्यस्य ये, ङसि इत्यस्य अस्, असि आगच्छति अस् भवति। ङस् इत्यत्रापि अस्। ओस् अस्ति, आम् अस्ति। इदानीं अत्र का बसंज्ञा अनन्तरं कलरिङ्ग् कुर्वन्तु। अस् इत्यत्र बसंज्ञा वा पदसंज्ञा वा? अस् इति यदा इदानीं बसंज्ञा कस्य? ततः पूर्वपदस्य बसंज्ञा। अत्र भ इति एवं स्थापनीयम्। बसंज्ञा फार् दि प्रीवियस् वर्ड्, न तु अस् इत्यस्य बसंज्ञा। प्रकृतेः बसंज्ञा। अत्र बसंज्ञा अस्ति। इदानीं टा इत्यस्य का संज्ञा? अजादिप्रत्ययः अस्ति, यचि भम्, बसंज्ञा। एवं अत्र बसंज्ञा अस्ति। एवमेव लिखन्तु कृपया। एतत् बहु मुख्य एक्सर्सैस् अस्ति। एतद् विना अग्रे गन्तुं न शक्यते। कृपया एतद् सीरियस्लि स्वीकरोतु। बसंज्ञा अस्ति भ्याम्। इदानीं सर्वत्र अत्रापि बसंज्ञा पदसंज्ञायाः प्राप्तिः अस्ति, परन्तु केवल बसंज्ञा अत्र स्वीक्रियते, यतोहि या परा अनवकाशा च इति उक्तम्। अत्र भ्याम् इत्यत्र इदानीं भ्याम् इति तृतीया द्विवचने भ्याम् इत्यत्र का संज्ञा? पदसंज्ञा। समीचीनम्। पदसंज्ञा भवति, पूर्वस्य पदसंज्ञा भवति। एवं भिस् इत्यत्र पदसंज्ञा भवति। ङे इत्यस्य एकारः अस्ति, अत्र बसंज्ञा। लिखन्तु कृपया। कलर् कोडिङ्ग् कुर्वन्तु। एतत् पिक्चर् मनसि आगच्छेत्। बसंज्ञा कुत्र, सर्वनामस्थानं कुत्र, पुल्लिङ्गस्त्रीलिङ्गे कथं टेबल्, नपुंसकलिङ्गे कथं टेबल् भविष्यति इति। एवं टेबल् द्वयं भवेत्। पुल्लिङ्गे स्त्रीलिङ्गे एक टेबल्, नपुंसकलिङ्गे एक टेबल्। कुत्र कुत्र पदसंज्ञा, कुत्र कुत्र बसंज्ञा, कुत्र कुत्र सर्वनामसंज्ञा, तदनुसारम् अग्रे कार्याणि। अतः एतद् मनसि सम्यक् आगन्तव्यम्। भ्याम् इत्यत्र पुनः पदसंज्ञा अस्ति।
ब्यस् इत्यत्रापि पुनः पदसंज्ञा पूर्वस्य पदसंज्ञा न तु प्रकृतेः न तु प्रत्ययस्य इदानीं ङसि इत्यत्र शीघ्रं वदतु बसंज्ञा भ्याम् इत्यत्र यदि जानन्ति चेत् लिखन्तु ङसि इत्यत्र बसंज्ञा भ्याम् इत्यत्र पदसंज्ञा पूर्वस्य ब्यस् इत्यत्र पदसंज्ञा पूर्वस्य ङस् इत्यत्र भसंज्ञा ओस् इत्यत्र का संज्ञा षष्ठी विभक्ति द्विवचन संज्ञा बसंज्ञा अजादि अस्ति अतः नी इत्यत्र इकारः अस्ति बसंज्ञा सुप् इत्यत्र हलादि अस्ति अतः पदसंज्ञा आम् इत्यत्र आम् इत्यत्र कदाचित् किं भवति यदागमाः तद्गुणीभूताः तद्ग्रहणेनैव गृह्यन्ते इति परिभाषा अस्ति इदानीम् आम् इत्यत्र यदि नुट्टागमः अस्ति इदानीं ह्रस्वनद्यापो नुट् इति रामानाम् इत्यत्र नुट्टागमः यदा भवति तदा नाम् इति नुट् टित् कुत्र आगच्छति आद्यन्तौ टकितौ आद्यवयवः सन् आगच्छति नाम् आम् इति पूर्वमेव आगच्छति नकारः नुट् एवं नाम इति भवति किल रामानाम् इत्यत्र षष्ठी विभक्ति बहुवचने नकारः मध्ये आगच्छति नकारः आगमः प्रत्ययस्य धर्मं स्वीकरोति तदा किं भवति यदि नुट् आगमः आगच्छति यदि नुट् आगमः आगच्छति तर्हि बसंज्ञा यदि नुडागमः नागच्छति यत्र यत्र नुट्टागमः नास्ति प्रक्रियायां तत्र पदसंज्ञा यत्र यत्र नुट् आगमः आगच्छति तत्र तत्र बसंज्ञा अवगतं वा महोदय सन्देहः अतो भिस् ऐस् सूत्रेण भिस् इत्यत्र ऐस् आदेशः भवति ऐ अजादिः आदेशस्य न स्वीक्रियते किल प्रत्ययस्य एव आगमः प्रत्ययधर्मं तित् आगमः यदि आगमः अस्ति मित्रवदागमः तस्य इदानीम् आगमः शत्रुवदादेशः मित्रवदागमः इत्युक्ते आगमः तद्धर्मं स्वीकरोति परन्तु आदेशः किमपि न करोति अये भवान् गच्छतु इति ಅವನ वेरटिट्टु दा वेल पाको सो आदेशः शत्रुवदादेशः तत् आगमः भिन्नस्वरूपः अत्र नुट् इति आगमः नाम आम् इत्यत्र प्रत्यये परे नुडागमः यत्र यत्र भवति ह्रस्वनद्यापो नुट् ह्रस्वान्तात् नद्यन्तात् आबन्ताच्च परे नुट् स्यात् इति ह्रस्वनद्यापो नुट् इति सूत्रस्य अर्थः
तत्र तत्र यत्र यत्र नुट्टागमः भवति तत्र किं भवति नामिति प्रत्ययः एव नामिति परिवर्तितं भवति तदा किं भवति अस्य बस अत्र बसंज्ञा न भवति पदसंज्ञा भवति यत्र नुट्टागमः अस्ति एवम् अत्र किं कर्तव्यं नामिति स्थापनीयं नाम इत्युक्ते मम स्क्रीन् पश्यतु तथा एव लेखनीयम् एतत् चार्ट् एकं चार्ट् कृत्वा प्रिण्ट् औट् स्वीकृत्य टेबल मध्ये भवेत् यावत् पर्यन्तं मनसि नागच्छति तावत् पर्यन्तं हा इदानीं पदसंज्ञा शुड बी इन डिफरेंट कलर अहं मया सर्वम् एकं कलर एव कृतवान् अहं कृपया क्षम्यताम् रेड ब्लू ग्रीन इति कुर्मः रेड किमर्थम् इत्युक्ते तत् प्रकृतेः संज्ञा प्रत्ययस्य संज्ञा तत् अस्माभिः यद्यपि समयं स्वीकरोति एतत् बोरिंग अस्ति चेत् परन्तु एतत् करणीयमेव यतोहि अग्रे क्लेशः भवति यदि सम्यक् न क्रियते चेत् एतत् कार्यं बसंज्ञा विश्वपा शब्दस्य भासंज्ञा एव कुत्र कुत्र विश्वपाम् इत्येव न कुत्र कुत्र बसंज्ञा इति नुडागमः नास्ति नुट्टागमः नास्ति विश्वपाम् इति नुटागमः नास्ति चेत् पदसंज्ञा बसंज्ञा सॉरी बसंज्ञा भसंज्ञा बसंज्ञा नुटागमः नास्ति चेत् बसंज्ञा इदानीं सुडागमः अस्ति चेत् सुट्टागमः वा सुट्टागमः इत्युक्ते हलादिः बसंज्ञा सुट्टागमः अस्ति चेत् हलादिः भवति हलादिः पदसंज्ञा भवति अत्र भ इति लिखितं सुप् इत्यत्र भ इति लिखितं तद् न स्पेलिंग करेक्शन स्पेलिंग करेक्शन वेर सर वेर सर पदसंज्ञा okay yeah you already corrected okay this chart very important chart. This is the summary of these three sutras. सुडनपुंसकस्य स्वादिषु असर्वनामस्थाने यचिभम् इदानीम् एतदेव चार्ट् नपुंसकलिङ्गे कथं भवति इति पश्यामः इदानीम् एतत्तु पुल्लिङ्गे स्त्रीलिङ्गे अभवत् नपुंसकलिङ्गे द होल थिंग रिमेन्स तत्र क्लेशः नास्ति नपुंसकलिङ्गे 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 किं भवति इत्युक्ते इदानीं सर्वनामस्थानसंज्ञा नास्ति परन्तु नपुंसकलिङ्गे किं भवति इत्युक्ते शी सर्वनामस्थानम् इति पृथक् सर्वनामस्थानस्य विभिन्न नियमः अस्ति इत्युक्ते जस् शस् नपुंसकलिङ्गे जस् शस् अत्र शस् इति भवति सॉरी वस्तुतः नपुंसकलिङ्गे वक्तव्यमेतत् परन्तु अत्रैव वदामि शस् जस् इत्यत्र किं भवति नपुंसकलिङ्गे एकनिमिषम् एतस्य ब्लैक कुर्मः एतत् सर्वं समानं तृतीयाविभक्ति एकवचनादारभ्य सप्तमीविभक्ति बहुवचनपर्यन्तं सर्वं समानं नपुंसकलिङ्गे अपि परन्तु सु औ जस् इदानीं सु इत्यस्य हलादिप्रत्ययः अस्ति सर्वनामस्थानं नास्ति सर्वनामस्थानं सुड नपुंसक अनपुंसकस्य इति उक्तत्वात् अत्र किं भवति अत्र पूर्वस्य
पदसंज्ञा वा पदसंज्ञा। पदसंज्ञा नपुंसकलिङ्गे अस्य पदसंज्ञा भवति। एवमेव औ इत्यत्र भसंज्ञा। भसंज्ञा। जस् शसोः अनन्तरं पश्यामः। अम् इत्यत्र भ। भ। औट् इत्यत्र भ। यतोहि भसंज्ञा। अत्र किं भवति, नपुंसकलिङ्गे सर्वनामस्थानस्य पृथक् सूत्रं विद्यते, शि सर्वनामस्थानम् इति। जस् शसोः शिः इति शि आदेशः भवति, तस्य सर्वनामस्थानसंज्ञा अस्ति, अतः अस्य सर्वनामसंज्ञा भवति। नपुंसकलिङ्गे तत् सूत्रं पश्यामः। एवं नपुंसकलिङ्गे एवं भवति टेबल्। शस् जस् इत्यत्र रेड् कुर्वन्तु, तदनन्तरं पश्यामः। परन्तु अन्यत्र सर्वत्र भ पदयोः एवं स्थितिः। मया पूर्वमेव स्लैड् मध्ये किमर्थं टैप् न कृतवान् इत्युक्ते दिस् शुड् बि लैक् अ बोर्ड् वर्क्। वस्तुतः एतत् प्रत्यक्षपाठे भवेत्, बोर्ड् वर्क् मध्ये भवेत्। अतः यथा बोर्ड् वर्क् भवति तथा एव करणीयम् इति मया एवं एषः क्रमः आदृतः। अस्तु, इदानीम् एतन्मध्ये किमपि प्रश्नः अस्ति वा? इदानीं किमर्थं ये पदसंज्ञा बसंज्ञा सर्वनामस्थानसंज्ञा इत्युक्ते तदाधारेण कार्याणि अग्रे उच्यन्ते। यदि बसंज्ञा अस्ति एवं करोतु, यदि पदसंज्ञा अस्ति एवं कर्तव्यम् इति अग्रे आगच्छति, तत्सर्वम् अग्रे उच्यते। एतत् कृपया सम्यक् पुनः, यद्यपि यकार एतत् सर्वं समीचीनतया भाति, सर्वं सम्यक् अवगतम् इति यद्यपि भाति, तथापि यदा शब्दाः आगच्छन्ति मध्ये पदसंज्ञा वा एतत् सर्वं निर्णेतुम् एतत् टेबल् आवश्यकं, प्राक्टिस् आवश्यकम्, अभ्यासः आवश्यकः। अतः कृपया सूत्रत्रयं सुडनपुंसकस्य स्वादिषु असर्वनामस्थाने यचिभम्, कृपया आकडारादेका संज्ञा, एतत् सर्वं कृपया सम्यक् अवलोकयन्तु। अग्रिमकक्षायां पुनः अनुवर्तयामः। विश्वपाशब्दस्य समाप्तिं कृत्वा हरिशब्दस्य विषये गच्छामः। आङ्गो नास्ति। हरिशब्दादारभ्य सर्वं सुलभमस्ति। हरि गुरु सर्वं समानं सुलभमस्ति। कृपया क्षम्यतां, मम इंटरनेट कनेक्शन इतोपि नागतम्। अहम् अद्य मध्ये गतमेव। बुधवासराभ्यन्तरे अहम् एतस्य समीकरणं करोमि। अग्रिमवासरे अपि बुधवासरे एव कक्षा भवति। ततः परम् इत्युक्ते वीक ऑफ 24th, if everybody agrees, we will have classes on Tuesdays and Thursdays. तद्विषये यदि कोऽपि क्लेशः अस्ति चेत् मह्यं मेल् प्रेषयन्तु। नो चेत् यदि 21 दिनाङ्कपर्यन्तं कस्यापि आक्षेपः न आगच्छति चेत् अहं ट्यूस्डेस् थर्स्डेस् वेबिनार् सेट् करोमि। मंडे वेड्नेस्डे फ्रैडे CBSE वेबिनार् कर्तुं प्रयत्नं करोमि। अतः ट्यूस्डेस् थर्स्डेस् सेम् टैम्। सदगोपन् महोदयः, भवतः क्लेशः अस्ति वा ट्यूस्डेस् थर्स्डेस्? क्लेशः नास्ति। क्लेशः नास्ति। महादेवन् महोदयः? नास्ति जी। सुजाता भगिनी? नास्ति जी। हाँ, एकवारं विद्या भगिनीम् अनुराधा भगिनीम् अपि पृच्छतु, पृष्ट्वा वदतु। निश्चयेन। हाँ, शारदा भगिनी भवत्याः? शारदा भगिनी गतवती प्रायः। अस्तु,
लागौट् कृतवती पद्मा भगिनी पद्मा मामी No, sir. ಟ್ಯೂಸ್ಡೇ ಟ್ಯೂಸ್ಡೇಸ್ ಥರ್ಸ್ಡೇಸ್ ಇದೇ 9 ಮಣಿಗೆ 9 ಪತ್ರ ಓಕೆ ಮಮ್ಮಿ अस्तु अग्रिमसप्ताहे बुधवासरे शुक्रवासरे एव मेल न प्रेष्यते already webinar is set so we will follow that webinar only after that 24th onwards we will follow Tuesday Thursday pattern 24th onwards अस्तु शुभरात्रिः धन्यवादाः नत्वा सरस्वतीं देवीं सुप्तां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः